श्रीवानरगीता श्रीपराशरसंहितायां श्रीपराशर उवाच शृणु मैत्रेय विप्रर्षे स्तोत्रं श्रीहनुमत्परं कृतं सर्ववानरैश्च श्रीवानरगीताभिधं स्तोत्रं सर्वोत्तमं चैव हनुमत्तत्त्वदर्शनं सर्वमायहरं चैव आदिव्याधिविनाशनम् अगस्त्येन पुरा प्रोक्तं सर्वेषां मुनिसन्निधौ इन्द्रेण याचितं चैतत् लोकोपकरणेच्छया इन्दोत परिपप्रच्छ सत्कृतं मुनिपुङ्गवम् अगस्त्यं च महात्मानम् आसीनं च सुखासने देवदेव बहाम्बोधेः दुस्तरात्कुलसेन्द्रियाः जनाः कथं तरन्तीह तन्मे वद कृपानिधे। श्री अगस्त्य उवाच हनुमन्तं कृतस्तोत्रं वानरैर्विमलात्मभिः पठन्ति ये सदा मर्त्याः तच्चित्तविमलात्मकाः तरन्ति भवपोधादिं प्राप्नुवन्ति हरेः पदम् आयुः कीर्तिर्यशश्चैव लभन्ते नात्र संशयः। ओम् अस्य श्रीवानरगीतास्तोत्रमन्त्रस्य अगस्त्यऋषिः जगति छन्दः श्रीहनुमान् देवता मारुतात्मज इति बीजम् अञ्जनासूनुरिति शक्तिः वायुपुत्र इति कीलकं श्रीहनुमत्प्रसादसिद्ध्यर्थे विनियोगः ध्यानं वामे जानुनि वामजानुमपरं ज्ञानाख्यमुद्रान्वितं यद्देशे कलयन्नुतो मुनिगणैरध्यात्मदक्षेक्षणः आसीनः कदलीवने मणिमये बालार्ककोटिप्रभः ध्यायन् ब्रह्म परं करोतु मनसा शुद्धिं हनुमान् मम सञ्जीवपर्वतोद्वार मनोदुःखनिवारय प्रसीद सुमहाबाहो त्रायस्व हरिसत्तम। श्रीसुग्रीव उवाच सुवर्णशैलस्य गवां च कोटिशतस्य कोटेश्च शतस्य यत्फलं दानस्य नैवास्ति समं फलं च ध्रुवं च तन्मारुतिदर्शनेन। श्रीगन्धमादनः उवाच हनुमन्निति मे स्नानं हनुमन्निति मे जपः हनुमन्निति मे ध्यानं हनुमत्कीर्तनं सदा। श्रीसुषेण उवाच रामभक्तचरितकथामृतं वायुतनय गुणानुकीर्तनं रामदास तव पादसेवनं सम्भवन्तु मम जन्म जन्मनि। श्री अंगद उवाच माता सुवर्चला देवी पिता मे वायुनन्दन बान्धावा हनुमद्भक्ता स्वदेशो भुवनत्रयं। श्रीनील उवाच भक्तकल्पतरुं सौम्यं लोकोत्तरगुणाकरं सुवर्चलापतिं वन्दे मारुतिं वरदं सदा। श्रीगवाक्ष उवाच वायुपुत्रेण महता यद्यदुक्तं करोमि तत् न जानामि ततो धर्मं मद्धर्मं रक्ष मां सदा। श्रीमैन्दव उवाच समीरसूते सततं त्वदाज्ञया त्वदंशकः प्रेरितमानसेन्द्रियः करोम्यहं यच्च शुभां शुभं प्रभो त्वत्प्रीतये मत्कृतमस्तु तत्सदा। श्रीद्विविद उवाच रामादीनां रणे ख्यातिं दातुं यो रामनादिकान् नावदीत् स्वयमेवैकस्तं वन्दे हनुमत्प्रभुं। श्रीशरभ उवाच भौमस्य वासरे पूजा कर्तव्ये हनुमत्प्रभो भवेत् सः शुचिरायुः श्रीपुत्रमित्रकलत्रवान्। श्रीगवयः आमेषीकृतमार्ताण्डं गोष्पदीकृतसागरं तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहं। श्रीप्रहस्तः उल्लङ्घ्य सिन्धो सलिलं सलिलं यशोकवाहिनीं जनकात्मजायाः आदाय तेनैव ददा लङ्कां नमामि त्वं प्राञ्जलिराञ्जनेयं। श्रीनल उवाच नमाम्यहं वायुजपादपङ्कजं करोमि त्वद्वायुजपूजनं सदा वदामि वातात्मजनाममङ्गलं स्मरामि वायुद्भवकीर्तनं शुभं। श्रीधर्मक उवाच सप्तषष्टिर्हतान् कोटिवानराणां तरस्विनां यः सञ्जीवनयामास तं वन्दे मारुतात्मजं। श्रीगज उवाच तनो बालपाशः पिता पर्वतीशः स्फुरद्बाहुदण्डो मुखे वज्रदंष्ट्रः सती चाञ्जना यस्य माता ततोऽन्यं न जाने न जाने न जाने न जाने। श्रीरुक्षराज उवाच बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्
पटुत्वं च हनुमत्स्मरणात् भवेत्। सम्पातिरुवाच नाशकं सीतशोकास्य श्रीरामानन्ददायिनं सुखप्रदं साधकानां वायुपुत्रं नमाम्यहं। श्रीवेगवानुवाच अञ्जनावरपुत्राय रामेष्ठाय हनुमते सर्वलोकैकवीराय ब्रह्मरूपाय ते नमः। श्रीरुद्रग्रीव उवाच हनुमत्सदृशं दैवं नास्ति नास्तीति भूतले तं पूजयन्ति सततं ब्रह्मा गौरी महेश्वराः। श्रीदधिमुखः आलोड्य वेदशास्त्राणि सर्वाण्यपि महर्षिभिः इदमेकं सुनिर्णीतं न दैवं हनुमत्परं। श्रीसुदष्ट्रमुवाच मङ्गलं हनुमन् नित्यं मङ्गलं कपिपुङ्गवः मङ्गलं चाञ्चनासूनो मङ्गलं राघवप्रिय। श्रीऋषभ उवाच करुणारसपूर्णाय जगदानन्द हेतवे कुच्चिष्टाखिललोकाय हनुमद्ब्रह्मणे नमः। श्रीपृथुरुवाच दाता दापयिता चैवं संहर्ता रक्षकस्तदा प्रेरकश्चानुमोदकश्च कर्ता भोक्ता कपीश्वरः। श्रीजाम्बवानुवाच भुक्तिमुक्तिप्रदं नाम विहाय हनुमत्तव संसरन्ति जना मूढाः किं विचित्रमतः परं। श्रीज्योतिर्मुख उवाच प्रार्थनाफलमिदं मम जन्मनश्च नेच्छामि किञ्चिदपरं हनुमन्महात्मन् त्वद्वा सदा सजनपादर जोनिकेत मस्मद्वितो भवतु सेवकपारिजात। श्रीसुमुख उवाच रसने रससारज्ञे मधुरास्वादकाङ्क्षिणि हनुमान्नाम पीयूषं सर्वदा रसने पिब। श्रीगोलाङ्कुल उवाच कुतो दुर्दिनं वा कुतो भौमवारः कृतो वैद्रुति तस्य भद्रां कथं वा कृतो वा व्यतिपातदोषच्युतं वा हनुमत्पदध्यानभीताशुभस्य। श्रीकुमुद उवाच त्रातारो भुवि पादाश्च मार्गाश्च रसने तव हनुमन्त्रिर्मिताः सन्ति जनानां हीनता कुतः। श्रीशतबलिरुवाच धन्यो रम्यनुगृहीतोऽस्मि पुण्योऽस्मि महितोऽस्म्यहं हनुमत्वत्पादाम्बोज सेवाभिभवयोगतः। श्रीकेसरी उवाच तत्त्वोऽन्यः शरणं नास्ति त्वमेव मम रक्षकः अतो मयि कृपादृष्ट्या हनुमन् रक्ष मां सदा। श्रीमारीच उवाच सदा पापो गनिष्ठूतं पापेषु हृष्टमानसं पापत्मानं महापापं रक्ष मां हनुमत्प्रभो। श्रीतरुण उवाच हनुमदाज्ञाय यच्च भावि तद्भवति ध्रुवं यद्भावि न तद्भावि वृथा देहपरिश्रमः। श्रीगोमुख उवाच अपराधशतं नित्यं कुर्वाणं मां नृशंसकं क्षमस्व दासबुद्ध्या त्वं हनुमन् करुणानिधे। श्रीपनस उवाच हनुमतो न परं परमार्थतो हनुमतो न परं परमार्थतः इति वदामि जानान् परमार्थतो न हि परं भवतोऽत्र विचक्षणः। श्रीसुषेण उवाच माता हनुमांश्च पिता हनुमान् भ्राता हनुमान् भगिनी हनुमान् विद्या हनुमान् द्रविणं हनुमान् स्वामी हनुमान् सकलं हनुमान्। श्रीहरिलोम उवाच इतो हनुमान् परतो हनुमान् यतो यामि ततो हनुमान् हनुमत्तोऽन्यं ननु नास्ति किञ्चित् ततो हनुमान् तमहं प्रपद्ये। श्रीरङ्ग उवाच यद्वर्णपदमात्राभिः सहसोच्चारणो भवेत् क्षमस्व त्वत्कृपादृष्ट्या हनुमन् प्रणतोऽस्म्यहं। श्रीविदुष्ट उवाच हनुमान् रक्षतु जले स्थले रक्षतु वायुजः अटव्यां वायुपुत्रस्तु सर्वतः पातु मारुतिः। फलश्रुतिः इतीदं वानरप्रोक्तं सर्वपापहरं वरं सर्वज्ञानप्रदं चैव सर्वसौभाग्यवर्धनम्। इमां वानरगीतं ये पठन्ति श्रद्धयान्विताः पुत्रान् पौत्रान् च भोगां च लभन्ते क्षणमात्रतः ऐश्वर्यं शाश्वतं चैव सुस्थिराः सम्पदस्तदा आयुर्दीर्घं च कीर्तिं च प्राप्नुवन्ति न संशयः। यः भुक्त्वाखिलान् कामान् आञ्जनेयप्रसादतः गच्छन्त्यन्ते पदं नित्यं पुनरावृत्तिवर्जितम् इति श्रीपराशरसंहितायां पराशरमैत्रेयसंवादे श्रीवानरगीता नाम षट्सप्तितमः पटलः।